ओम श्री गुरुभ्यो नमः हरि ओम दैवीं धियं धियं दैवीं मनामहे मनामहे धियं दैवीं धियं मनामहे धियं मनामहे धियं मनामहे सुमृडेकाकुं सुमृडेकां मनामहे धियं मनामहे सुमृडेकां मनामहे सुमृडेकाकुं सुमृडेकां मनामहे सुमृडेकां भिष्टके सुमृडेकां मनामहे सुमृडेकां भिष्टके सुमृडेकां भिष्टके वर्चोधां भिष्टके सुमृडेकां भिष्टके वर्चोधां सुमृडेकामिति सुमृडेकां भिष्टके वर्चोधां भिष्टके वर्चोधां यज्ञवाहसं वर्चोधां भिष्टके वर्चोधां यज्ञवाहसं वर्चोधां यज्ञवाहसकं सुपारा यज्ञवाहसं वर्चोधां यज्ञवाहसकं सुपारा वर्चोधामिति वर्चहाधां यज्ञवाहसकं सुपारा यज्ञवाहसकं सुपारा नो न सुपारा यज्ञवाहसकं सुपारा नः यज्ञवाहसमिति यज्ञवाहसं सुपारा नो न सुपारा नो असदसन्न सुपारा नो असद सुपारेति सुपारा नो असदसन्नो नो असत्वशेवशे सन्नो नो असत्वशे सत्वशेवशे सदसत्वशे वशगिति वशे ये देवा ये देवा मनोजाता देवा ये देवा मनोजाताः देवा मनोजाता देवा मनोजाता मनोगिजो मनोजाता देवा मनोजाता मनोगिजः मनोजाता मनोगिजो मनोजाता मनोयुज सुदक्षा मनोगिजो मनोजाता मनोयुज सुदक्षाः मनोजाता गिति मनः जाताः मनोयुज सुदक्षा मनोयुज सुदक्षा दक्षपितारो सुदक्षा मनोगिजो मनोयुज सुदक्षा दक्षपितारः मनोगिजगिति मनः गिजः सुदक्षा दक्षपितारो सुदक्षा असुदक्षा दक्षपितारस्ते ते दक्षपितार सुदक्षा असुदक्षा दक्षपितारस्ते सुदक्षा इति सुदक्षाः दक्षपितारस्ते ते दक्षपितारो दक्षपितारस्ते नो नस्ते दक्षपितारो दक्षपितारस्ते नः दक्षपितार इति दक्षपितारः ते नो नस्ते ते नः पान्तु नस्ते ते नः पान्तो नः पान्तु नो नः पान्तु ते पाहन्तु नो नः पान्तु ते पाहन्तु ते नो नस्ते पान्तु ते नः ते नो नस्ते ते नो वन्तु नस्ते ते नो वन्तो नो वन्तु तेभ्यस्तेभ्यो वन्तु नो वन्तु तेभ्यः अवन्तु तेभ्यस्तेभ्यो वन्तु तेभ्यो नमो नमस्तेभ्यो वन्तु तेभ्यो नमः तेभ्यो नमो नमस्तेभ्यस्तेभ्यो तेभ्यो नमो नमस्तेभ्यस्तेभ्यो नमस्तेभ्यः नमस्तेभ्यस्तेभ्यो नमो नमस्तेभ्य स्वाहा तेभ्यो नमो नमस्तेभ्य स्वाहा तेभ्य स्वाहा तेभ्यस्तेभ्य स्वाहाग्ने स्वाहा तेभ्यस्तेभ्य स्वाहाग्ने स्वाहाग्ने त्वन्तमग्ने स्वाहाग्ने त्वम् अग्ने त्वन्तमग्ने त्वगुं सुसुत्वमग्ने त्वगुं सुसुत्वं त्वगुं सुजागृहि गुं सुसुत्वं त्वगुं सुजागृहि सुत्वं त्वगुं सुजागृहि सुजागृहि वयं जागृहि सुजागृहि वयं जागृहि वयगुं सुसु वयं जागृहि वयगुं सुसु वयगुं सुमन्दिशीमहि सुवयं वयगुं सुमन्दिशीमहि सुमन्दिशीमहि गोपाय मन्दिशीमहि सुमन्दिशीमहि गोपाय मन्दिशीमहि गोपाय मन्दिशीमहि गोपाय नो गोपाय मन्दिशीमहि गोपायनः गोपायनो नो गोपाय न स्वस्तगे नो गोपाय नो गोपाय न स्वस्तगे स्वस्तगे नो न स्वस्तगे प्रबुधे स्वस्तगे नो न स्वस्तगे प्रबुधे स्वस्तगे स्वस्तगे प्रबुधे नो न प्रबुधे स्वस्तगे प्रबुधे नः प्रबुधे नो न प्रबुधे नः पुनो नः प्रबुधे नः पुनः प्रबुधगिति प्रबुधे नः पुनो नो नः पुनर्ददो ददः पुनो नो नः पुनर्ददः पुनर्ददः दध इति ददः त्वमग्ने अग्ने त्वन्तमग्ने व्रतपा अग्ने त्वन्तमग्ने व्रतपाः अग्ने व्रतपा अग्ने व्रतपा अस्सि व्रतपा अग्ने व्रतपा असि व्रतपा अस्सि व्रतपा असि देवोऽसि व्रतपा असि देवः असि देवो अस्सि देव आ देवो अस्सि देव आ देव आमर्त्येषु मर्त्येष्वा देवो देव आमर्त्येषु मर्त्येष्वा मर्त्येष्वा येत्या त्वं यज्ञेषु यज्ञेषु त्वं यज्ञेष्वीड्यो यज्ञेषु त्वं यज्ञेष्वीड्यः
यज्ञेश्वेड्यो यज्ञेश यज्ञेश्वेड्यः ईड्यैतीड्यः हरिः ओम्